विज्ञापनमवधानेन श्रूयताम् अस्य श्रीमद्भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य पुरुषोत्तमस्य जगत्कुटुम्बिनः जगद्रक्षणार्थमवतीर्णस्य श्रीमहालक्ष्मी गोदा समेतस्य श्री ज्वालोग्रगण्डभैरुण्ड योगानन्द लक्ष्मीनारसिंहस्वामिनः दिव्य परिपूर्णानुग्रहेण एतेषाम् भगवद्भक्तानाम् अखण्डायुरारोग्य सकलैश्वर्याभिवृद्ध्यर्थम् विश्वशान्त्यर्थम् लोककल्याणार्थम् सर्वसम्पत्समृद्ध्यर्थम् सङ्कल्पिता नवाह्निक एककुण्डात्मक वार्षिक ब्रह्मोत्सवाख्य कर्म कर्तुम् योग्यता सिद्धिरस्ति अनुगृह्णन्तु भवन्तः योग्यता सिद्धिरस्तु गृहीतः श्वासने उपविश्य मृत्यो विहवेश्वस्तु भयम् द्वेन्द्रास्तनुवम् भुषेमास्मै प्रजयामातनोभिर्मारधामद्विषते सोमराजन्ने निर्मण्यम् प्रतिनुदन् पुरस्तादभ्यो गोपा परिपाहित् नस्तोऽत्यञ्चोयन्तु निगुतः पुनस्ते महिषान् चित्तम् प्रबुधा विनेशते धातॄणाम् भुवनस्य यस्पतिर्देव सुवितारमधिनातिशाहो यज्ञमश्विनो भा बृहस्पतिर्देवाः पान्तु यजमानन्यर्थात् यचानो महिषः शर्म यगोसदस्मिन् पुरुहोतः पुरुक्षो नः प्रजाये हर्यश्वमृडयेन्द्रमानो रीरिषो मापराधाः सपत्ना अपदे भवन्विन्द्राज्ञिभ्यामवबाधामहेताः रुद्रादित्या उपरिस्पृशम् भोग्रन्थेत्तारमधिराजमक्रन् वाञ्छमिन्द्रममुतो हवामहे योगोजिद्धनजिदस्वजिद्यः तन्नो यज्ञम् विहवेदुषस्वास्य कुर्मो हरिवो मेदिनम् त्वा देवीम् वाचमजनयन्त देवास्ताः विश्वरूपाः पशवो वदन्ति मानो मन्त्रेशमोर्जम् दुहानाधेनुर्वागस्मानुपसुष्टुतैतु अयम् मुहूर्तस्य मुहूर्तोऽस्तु भादीनाम् गुरुम् पूर्वमिन्दिरा गृहमेधिलो पाञ्चरात्र प्रवर्तारम् वन्दे नारायणम् प्रभुम् विश्वक्सेनम् दधातार्क्ष्यम् भरद्वाजम् कपिञ्जलम् वसिष्ठादिमुनीन् वन्दे पाञ्चरात्र प्रवर्तकान् श्याम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजौ नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये यद्विरदवक्त्राद्याः पारिषद्याः परश्वतौ निघ्नन्ति सततम् विश्वक्सेनम् तमाश्रये लग्नम् सुदिनम् तदेव ताराबलम् चन्द्रबलम् तदेव विद्याबलम् दैवबलम् तदेव लक्ष्मीपदे तेऽङ्घ्रियुगम् स्मरामि योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानेतर्मधर्मवा सकलकल्याणभाजनम् यत्र जायते समदम् नित्यम् व्रजामि शरणम् हरिम् सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलो येषाम् हृदिस्थो भगवान् मङ्गलाय तनो हरिः यस्तेषाम् जयस्तेषाम् कुतस्तेषाम् पराभवः येषामिन्द्रीवरस्यामोर्दयस्थो जनार्दनः धामपहर्तारौ दातारौ सर्वसम्पदा भोगाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम् श्रीलक्ष्मीनारायणाभ्याम् नमः श्रीसीतारामाभ्याम् नमः श्रीमहालक्ष्मी गोदा समेतस्य श्री नृसिंह परब्रह्मणे नमः श्रीमदनन्दगरुड विश्वक्सेनादि भक्तपरिवारेभ्यो नमः द्वारपालकेभ्यो नमः श्रीकेशवादि चतुर्विंशतिमूर्तिभ्यो नमः पराङ्कुश परकालयामुनयतिवराधि पूर्वाचार्येभ्यो नमः सर्वेभ्यः श्रीवैष्णवेभ्यो महाभागवतेभ्यो नमः नमस्कारम् कुर्यात् आचार्यः दर्भेश्वासेनो दर्भान् धारयमानः
पवित्रपाणिः प्राणानायम्या ओम पृथिव्याः पृष्ठऋषिः श्रीकूर्मो देवता सुकलं छन्दः आसने विनियोगः अनन्तासनाय नमः सर्वस्य परब्रह्म ऋषिः परमात्मा देवता दैवी गायत्री छन्दः प्राणायामे विनियोगः ओम शुभाभ्युदयार्थं च शुभे शोभने मंगले मुहूर्ते अत्र पृथिव्यां जम्बूद्वीपे भरतवर्षे भरतखण्डे शकाब्दे मेरोर्दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरदिक्प्रदेशे श्रीकृष्णागोदावरयोर्मध्यदेशे शोभनदेवालये श्रीयादाद्रिक्षेत्रे आस्थानमण्डपे समस्त देवता भगवद्भागवत आचार्य सन्निधौ अद्य ब्रह्मणः द्वितीयपरार्धे श्री श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री प्रभवादिषष्टि संवत्सराणां मध्ये स्वस्ति श्री शोभकृत् नाम संवत्सरे उत्तरायणे शिशिरऋतौ फाल्गुनमासे शुक्लपक्षे अद्य प्रतिपद्यां शुभतिथौ वासरः इन्दुवासरे शुभवासरे शुभनक्षत्रे शुभराभाद्रा नक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषविशिष्टायाम् अस्यां शुभतिथौ अस्य श्रीमद्भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य देवदेवस्य पुरुषोत्तमस्य जगत्कुटुम्बिनः जगद्रक्षणार्थमविनय अवतीर्णस्य श्रीमहालक्ष्मी गोदा समेतस्य श्रीज्वालोग्रगण्डभैरण्ड योगानन्दलक्ष्मी नारसिंहस्वामिनः दिव्य परिपूर्ण अनुग्रहेण विश्वशान्त्यर्थं लोककल्याणार्थं सर्वसम्पत्समृद्ध्यं च संकल्पिता नवाह्निक एककुण्डात्मका वार्षिक ब्रह्मोत्सव कर्मणः पूर्वाङ्गौ स्वस्तिवाचन पूर्वक रक्षाबन्धन महोत्सव कर्म करिष्यमाणः तदादौ द्रव्यशुद्ध्यर्थौ वासुदेव पुण्याहवाचनं करिष्ये तदंग निर्विघ्नेन परिसमाप्त्यर्थं श्री विश्वक्सेन आराधनं करिष्ये एतत् कर्म श्रीपाञ्चरात्र शास्त्र दिव्यागमोक्त प्रकारेण सम्भावितनयनेन सम्भावितद्रव्येण यथा ज्ञानः करिष्यमाणानुग्रहात् करिष्यमाणः कुण्डमण्डपयागोपकरणादि समस्त द्रव्यशुद्ध्यर्थं च वासुदेव पुण्याहवाचनं करिष्ये तदंग निर्विघ्नेन परिसमाप्त्यर्थं श्री विश्वक्सेन आराधनं च करिष्ये तदंग पात्रासादनं च करिष्ये ओम शन्नो देवेरभुष्टाय आपो भवन्तु श्री अर्घ्यरूपिण्ये नमः इत्यर्घ्यम् ओम गंगायै पितृप्रियकरायै पाद्यरूपिण्ये नमः इति पाद्यम् ओम सरस्वत्यै अमृतरूपिण्ये आचमनीयात्मन्यै नमः इत्याचमने ओम वरुणाय स्नानीयात्मन्ये नमः इति स्नानीयम् ओम शान्त्यै शुद्धोदकरूपिण्ये नमः इति शुद्धोदकम् परिकल्पयामि वैकुण्ठात् विरजानद्यै नमः आगच्छागच्छेति विरजानदीमावाह्य अष्टाक्षरिया सप्तवारमभिमन्त्रया अर्घ्यादिपात्रेषु किञ्चित् जलं निक्षिप्य शेषजलेन अस्त्रमन्त्रेण पूजापकरणानि प्रोक्षयेत् ओम तुम्हो घंटायै नमः ओम धूम धूमोगिराय नमः धूमपात्र ओम रं जगज्योतिरूपाय नमः सदीपं दीपपात्रं च भावाख्य धूपदीपै अभ्यर्चयेत् ओम धूपमाघ्रापयामि दीपं सन्दर्शयामि
गजाश्वमुखसेवितः प्रसंसवदनश्चान्द्रप्रभाकरसमप्रभा नेत्रभानरसेकेशो विश्वरक्षापरायणः भक्तान्तराय विध्वंसे आर्यामार्त्यः कृपानिधिः विश्वक्सेनं चतुर्बाहु शङ्खचक्रगदाधरौ आसेनन्तर्जने हस्तम् विश्वक्सेनन्तमाश्रये समुचीलान्यवेत्परितो वदन्ति विश्वक्सेनान्नयन्ति योऽस्मान् द्वेष्टयम् च वयम् विस्मा विश्वक्सेनाभिवृषदा हवे तत्पुरुषाय विद्महे वेत्रहस्ताय धीमहि शान्तप्रचोदयात् विश्वक्सेनमावाहयामि भुवः विश्वक्सेनमावाहयामि शुभः विश्वक्सेनमावाहयामि भूर्भुवस्वः विश्वक्सेनमावाहयामि परिवाराय श्रीमते विश्वक्सेनाय नमः स्वागता प्रतिमा स्थापना अभिमुखे गणमुद्रा प्रदर्श्य हृदयाय नमः ओम शिखायै ओम कवचाय ओम नेत्राभ्यास्त्राय भट विश्वक्सेनमुद्रां प्रदर्श्य परिवाराय श्रीमते विश्वक्सेनाय नमः तयोः अर्घ्यं समर्पयामि परिवाराय श्रीमते विश्वक्सेनाय नमः तयोः पाद्यं समर्पयामि परिवाराय श्रीमते विश्वक्सेनाय नमः आचमनीयं समर्पयामि परिवाराय श्रीमते विश्वक्सेनाय नमः औपचारिकेन स्नानो नाबोहिष्ठामयो भुवस्थान ऊर्जे दधातनाय चक्षसे शिवनभारतस्तस्य भाजयते हनः मातरः रङ्गमामभोजस्य क्षयाय जन्मथा जनयथा जनः परिवाराय श्रीमते विश्वक्सेनाय नमः अनन्तरं शुद्ध आचमनीयं समर्पयामि परिवाराय श्रीमते विश्वक्सेनाय नमः अक्षतान् समर्पयामि पाराय श्रीमते विश्वक्सेनाय नमः पुण्ड्रान् धारयामि नारायणाय विद्महे वासुदेवाय धीमहि विष्णुप्रचोदयात् परिवाराय श्रीमते विश्वक्सेनाय नमः वेदार्थमक्षतान् समर्पयामि यज्ञोपवेदं परमं पवित्रं प्रजापतेर्यत्सहजं पुरस्तात् यस्वमग्र्यप्रतिमल्यशुद्धौ यज्ञोपवेदं बलमस्तु तेजः परिवाराय श्रीमते विश्वक्सेनाय नमः श्रीचन्दनं समर्पयामि गन्धद्वारान्दुराभरजान् नित्यपुष्टाङ्गरीश्वरीं सर्वभूतानां दामिह बह्वये श्रियो परिवाराय श्रीमते विश्वक्सेनाय नमः चूर्णं समर्पयामि परिवाराय श्रीमते विश्वक्सेनाय नमः लेवनं समर्पयामि परिवाराय श्रीमते विश्वक्सेनाय नमः पूजयामि ॐ श्रीमते नमः सूत्रवत्या समेताय नमः सेनेशाय नमः सर्वपालकाय नमः शोभनाङ्गाय नमः मणिकुण्डलधराय नमः तप्तकाञ्चनभूषणाय नमः हरिभद्राय नमः हरिप्रियाय नमः सर्वशास्त्रार्थतत्त्वज्ञाय नमः सर्वाभीष्टफलप्रदाय नमः परिवाराय श्रीमते विश्वक्सेनाय नमः नानाविधपरिमलपत्रकुसुमाञ्जलिं समर्पयामि धूपमाघ्रापयामि ऊर्ध्वानन्दिवारतिं पृथिव्या वैश्वानरमृदाय जातमग्न्यो सम्राजपतिजलानामासन्नापात्रं जलयन्त देवा दीपं दर्शयामि दीप्यस्वराधवेदो मघ्नल्निर्दुम्बा पशोभश्च मह्यमावह जीवनं च दिशो दिशा परिवाराय श्रीमते विश्वक्सेनाय नमः धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि भागशः तत्र आसादित काश्मीरफलोपहार नैवेद्यो समर्पयामि प्रोक्ष्मैशिच्या शोषणदाहन प्लावनादिभिर्विरोध्य सुरभूषमत्रया मृगीकृत्य ॐ त्रया निवेद्य ॐ देवस्य त्वादविदप्रभवेश्वरो बाहुभ्यां पुरुषोस्ताभ्यां मध्ये मध्ये पानीयं समर्पयामि जलामोषणं समर्पयामि
समर्पयामि प्रक्षालयामि बालौ प्रक्षालयामि ताम्बूलौ समर्पयामि मन्त्रपुष्पदक्षिणां समर्पयामि नतो देवा वल्दनायता विष्णुर्विचक्रमे सप्तधामभिः दक्षिणाकौ ताम्बूलौ समर्पयामि मधुरदेवम् ॐ दानोहिगोषेद्यागवेदोगामश्वं बलधञ्जगते अभिभ्रदग्धाय श्रिया मातरेकादया गोविन्दा अनया ध्यान आवाहनादि षोडशोपचार पूजया आवाहित श्री विश्वक्सेन सुप्रेतस्य प्रसन्ना वरदो भवतु उत्तरे कर्मण्यविघ्नमस्तु भवन्तु महान्तो न गृह्णन्तु उत्तरेर्वकर्मण्यविघ्नमस्तु विश्वक्सेनं यथा स्थानमुद्वासयामि ॐ यज्ञेन यज्ञमेदन्तो देवाः तानि धर्माणि प्रथमायासन्नेहनागो महिमानः सजन्ते यत्र पूर्वे साध्यासन्तिर्देवाः शोभनार्थे क्षेमाय पुनरागमनाय च विश्वक्सेन प्रसादं भगवत्पादमूले समर्प्य भवति शिराय पुरुषः शरेन्द्रिय आयुष्येन्द्रिये प्रतिष्ठते प्रसाद सिद्धिरस्तु ॐ भूमिर्भूम्नेति भूमौ सम्प्रोक्ष्य ॐ भूमिर्भूम्नाद्योर्वरेणान्तरिक्षं महित्वा देव्यदितेऽग्निमल्लादमल्लाध्यायादथे धनुर्धरायेति भूमौ सम्प्रार्थ्य ॐ धनुर्धरायै विद्महे सर्वसिद्धेति धीमहि तन्नो धरा प्रचोदयात् द्वारेति गोमयेनानिलिप्य ॐ गन्धद्वारां दुराधरशान् नित्यपुष्टाङ्गरीशलीं ईश्वरीं सर्वभूतानां तामिहो बह्वये श्रिया आपवन्नन्दति पञ्चचूर्णैरलङ्कृत्य ॐ आपवन्दन्तु देवसे दीर्घायुत्वाय वर्तसे यस्तारुणाकीरिणामन्यमानो मर्त्यं मर्त्यो भोहवीमि सुवासैरि वस्त्रं निधाय ॐ युवासुवासा परवीनागात्सौ श्रेयान् भवति जायमानः बन्धेराधकमयोन्मयन्ति स्वाधियो मनसा देवयन्तः ग्रीष्मो हेमन्तमन्त्रेण शालितण्डुलान् निक्षिप्य ॐ ग्रीष्मो हेमन्तौतनो वसन्तः शरद्वर्षा सुवितन्नोऽसु तेषा मृगोणागो सुरसारदानान् निघातयेषामभये स्यामा मध्ये अष्टदलपद्मं लिखित्वा ॐ प्राकारमिन्द्र कवितारविन्द्रो हवे हवे स्वभगोषो रविन्द्रो हुवेन शक्रं पुरुहूतमिन्द्रज्ञ स्वस्ति नाम भवाधात्विन्द्रः नागेति मन्त्रेण प्रागुदवग्रान् दर्भालास्तीर्य ॐ धन्वनागा धन्वनादित्ययेम धन्वना देव्रा समुदोदयेम धनधनशरोरवगानं गृह्णाति धन्वना सर्वा प्रतिशोदयेम कलशेष्वितिमन्त्रेण सलक्षणं कलशं निक्षिप्य ॐ मा कलशे सुधावति पवित्रे परिषच्यते उग्रैर्यज्ञेषु वर्धते देवीरिति गन्धोदकं पूरयित्वा ॐ शन्नो देवीरभिष्टायापो भवन्तु पीतये शय्योरभिस्रावन्तु नः आपो वा इत्यभिमन्त्र्या ॐ आपो वा इदं सर्वं विश्वाभूतान्यापः प्राणावापरवापो नवापो मृतवापः सम्राडापो स्वराडापश्चन्दापश्यापो ज्योतिर्गुष्यापो यशोगुष्यापः सत्यमापः सर्वा आपो भूर्भुवस्सुवापो देवस्यत्वेति मन्त्रेण ऊर्ध्वाग्रौ कूर्चं निक्षिप्य ॐ देवस्य द्वादशविदप्रथमेश्वरार्बाहुभ्यां भूष्णोहस्ताभ्यामाददे प्रभो यज्ञेष्विति च्युतवल्लवान् निक्षिप्य ॐ प्रभो यज्ञेषु देवयन्तो अर्चन्त्यावानवाभिपृथिवे सध्यै येषां ब्रह्माण्यसामानि विप्रा विश्वग्नयन्ति वनीनोनि शाखाः फलनीरिति नारिकेलफलं विन्यस्य ॐ या फलनीर्या फला पुष्पायाश्च पुष्पिणी
बृहस्पति प्रसोदास्तानो मुञ्चन्द्वमोहसः तस्मिन् कुम्भस्थजलौ शोषयामि गाहयामि शोषयामि दाहयामि प्लावयामि सुरभे नमः ओम ब्रह्ममाधारशक्त्यै नमः ओम भूर्भुवस्सुवः नमः ओम भावनन्दाय नमः ओम धनधरण्ये नमः ओम धनधर्माय नमः ओम ज्ञानाय नमः ओम वैराग्याय नमः ओम महिमैश्वर्याय नमः ओम भद्रमाय नमः ओम ब्रह्मज्ञानाय नमः ओम वैराग्याय नमः ओम मनेश्वर्याय नमः ओम भूषासुराय नमः ओम ब्रह्मवेदाय नमः ओम यजुर्वेदाय नमः ओम सामवेदाय नमः ओम ब्रह्मवेदाय नमः ओम भौतिकाहंकाराय नमः ओम योगेशाहंकाराय नमः ओम वैकारिकाहंकाराय नमः ओम संसर्गुणाय नमः ओम ब्रह्मजोगुणाय नमः ओम दमदमोगुणाय नमः ओम महेतो यदे नमारुतव्योमातुनयं फुल्पमः ओम महारूपाय विवामणे नमः ओम ब्राह्मण्यमण्डलाय नमः ओम सांसोममण्डलाय नमः ओम भासूर्यमण्डलाय नमः ओम ब्रह्मपद्माय नमः योगपीठं परिकल्प्य योगपीठाधिदेवताभ्यो नमः गन्धं समर्पयामि पुष्पाणि समर्पयामि धूपमाघ्रापयामि दीपौ सन्दर्शयामि तस्मिन् ओम ओम प्रधानावस्थितः तदनुग्रहकाम्यः उज्जलावतार महाभिमन्त्रसिद्धिदा मन्त्रशरीर ओम नमो नमः ओम ब्रह्म सहस्रारं फट् भगवन् सुदर्शन आगच्छ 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 स्वाहा प्रणाम सपरिवाराय श्रीमते सुदर्शनालसे ओम ज्ञानाय नमः उत्तरकलशे ओम धर्माय नमः प्रणाम स्वागत प्रतिमा स्थापना अभिमुखीकरणपरामृदर्श्य ओम चक्राय स्वाहा ओम विचक्राय स्वाहा ओम सुचक्राय स्वाहा ओम सूर्यचक्राय स्वाहा ओम ज्वालाचक्राय स्वाहा ओम श्री महासुदर्शनचक्राय स्वाहा अस्त्रशङ्खा चक्र गदा वनबालमुद्रां प्रदर्श्य प्रत्येकचक्रमुद्रां दर्शयेत् ध्यानो चक्रं कुल्तं कृपालं परशुभशे गङ्गोदण्डपाशो हलमुसलगणावज्रशूलांष्टहेतेर्भ्यस्तव्यैर्दधदुलबलस्तम्भिदारातिदर्पैः हस्तेजोऽभिमानेन रगविजयिनो जुम्भतां सम्पदेवः सपरिवाराय श्रीमते सुदर्शनाय नमः तयोः अर्घ्यं समर्पयामि सपरिवाराय श्रीमते सुदर्शनाय नमः तयोः पाद्यं समर्पयामि सपरिवाराय श्रीमते सुदर्शनाय नमः पानीयं समर्पयामि सपरिवाराय श्रीमते सुदर्शनाय नमः औपचारिकेन स्नानम् ॐ तच्छय्यावृणीमहे यज्ञाय यज्ञपदये स्वस्तिरस्तु नः सर्वानसेभ्यः ऊर्ध्वन्दिगातु भेषजान्नास्तद्विपदे चतुष्पदे शान्तिः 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 परिवाराय श्रीमते सुदर्शनाय नमः अनन्तरं शुद्ध आचमनीयं समर्पयामि परिवाराय श्रीमते सुदर्शनाय नमः वस्त्रयज्ञं समर्पयामि वस्त्राणि बेवसावसाथे युवोरच्छिद्रामन्दवोह सर्गाः अवातिरतमनुतानि विश्वर्तेन मित्र करुणा सचेथे परिवाराय श्रीमते सुदर्शनाय नमः ऊर्ध्वपुण्ड्रान् धारयामि परिवाराय श्रीमते सुदर्शनाय नमः परिवाराय श्रीमते सुदर्शनाय नमः दिव्यश्रीचन्दनं समर्पयामि परिवारां दुराधर्षां नित्यपुष्टां करीषिणे ईश्वरीं सर्वभूतानां दामिह बह्वये श्रिया परिवाराय श्रीमते सुदर्शनाय नमः चूर्णं समर्पयामि कुमादिविलेपनं समर्पयामि परिवाराय श्रीमते सुदर्शनाय नमः
पुष्पमालिकां धारयामि आजने ते परायणे दूर्वारोहन्तु पुष्पिनी हृदाष्टपुण्डरीकाणि समुद्रस्य गृहायिने पुष्पैः पूजयामि सपरिवाराय श्रीमते सुदर्शनाय नमः ओम सुदर्शनाय नमः ओम चक्रराजाय नमः ओम त्रिलोचनाय नमः ओम षट्कोणान्तర संवर्तिने नमः ओम सहस्राराय नमः ओम आचक्राय नमः ओम विचक्राय नमः ओम सुचक्राय नमः ओम सूर्यचक्राय नमः ओम ज्वालाचक्राय नमः ओम महासुदर्शनचक्राय नमः परिमलपत्र पुष्पान् समर्पयामि सुपरिमलधूपमाघ्रापयामि मूर्धानन्दोर्भव्यावैश्वानरहृदाय जातभग्न्यो सम्राजपति सञ्जनानामासन्नामात्रं जनयन् देवाः प्रत्यक्षदीपं दर्शयामि ॐ मुद्देरस्वजातवेदो भग्नन्निरतिं मम जीवनं च दिशो दिशा धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि परिवाराय श्रीमते सुदर्शनाय नमः वाणिमी फलं निवेदयामि परिशिष्य शोषणदाहन प्लावनादिभिर्विशोध्या क्षेत्रयामृतीकृत्य ॐ देवस्य त्वासविदुप्रसवेश्वरोर्बाहुभ्यां भूषोहस्ताभ्यादते मध्ये मध्ये पानीयं समर्पयामि उत्तरापोषणं समर्पयामि प्रक्षालनं समर्पयामि बालौ प्रक्षालयामि ताम्बूलं समर्पयामि पूर्णमन्त्रपुष्पदक्षिणां समर्पयामि गर्भस्थौ हेमबीजं विभावसो पुण्यफलदमभिशान्तिं प्रयच्छ मे सपरिवाराय श्रीमते सुदर्शनाय नमः ॐ ज्ञानाधिगोत्सेत्यादवेदो गावश्वं पुरुषं जगद अविभ्रदग्नाय श्रियामा परिपादया अनया ध्यान आवाहनादि षोडशोपचारपूजा आवाहिता श्री सुदर्शन प्रियता एवं धर्मज्ञान प्रियता कुम्भस्य चतुर्दक्ष चतुरामूर्तिवान्विन्यस्य तेषां हस्तेः प्रागादिक्रमेण शिवा आपस्सन्विधि प्रतिवचनं शिवापस्सन्तु गन्धाः सुगन्धाः पान्विधि प्रतिवचनं सुगन्धाः पान्तु अक्षताः स्वस्त्यक्षताः पान्विधि प्रतिवचनं स्वस्त्यक्षताः पान्तु पुष्पाणि सुपुष्पाणि पान्विधि प्रतिवचनं सुपुष्पाणि पान्तु सौमनस्य वस्तु दक्षिणाः स्वस्ति दक्षिणाः पान्विधि प्रतिवचनं स्वस्ति दक्षिणा पान्तु ऐश्वर्यवस्तु बहुभेयं चास्तु दर्भाः स्वस्ति दर्भाः पान्विधि प्रतिवचनं स्वस्ति दर्भाः पान्तु पवित्रमस्तु प्रसीदन्तु भवन्तः भवत्पुरुणज्ञातपुण्यास्वादयिष्ये स्पृशन् गुरोः पुण्याहं वाचयेत् ॐ भगवतो वरेणां भगवतो वीरेण भगवतेजसा भगवतकर्मणा भगवतं कर्म करिष्यामि ॐ भगवानेव स्वदीयां स्वरूपस्थे प्रवृत्ति स्वशेषदैकरसेन अनेनात्मना स्वार्थस्वकर्तृभावेन स्वकीयकल्याणतपान् एकगुण्डात्मक वार्षिक ब्रह्मोत्सव अंगत्वेन अखिल परिजन परिषदा अर्पितम् उपक्रमते ओम भगवान पवित्र ओम वासुदेव पवित्र ओम तादु पवित्र ओम तत्सत्सत्या
విధి ప్రతివచనం నారాయణాయ విద్మహే వాసుదేవ నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్ ఏకపదే ద్విపదే త్రిపదే చతుష్పదే పంచదశే హస్తే రేయాయ విశరాయ వదాయ మనోరథే సాధో ప్రాపదే ప్రకృతి పరం బ్రహ్మ ఓం యః సర్వేశ్వర సర్వదర్శే సమర్థరవే స్వారాధయన్ అయ్యో రాధిరహంతః భగవాన్ దీర్ఘాయురస్తు శివమానేయమస్తు అక్షతేరక్షతశ్చాస్తు సౌమనస్యమస్తు భగవాన్ వాసుదేవ కరోతి ఓం భగవాన్ వాసుదేవో వర్ధతా సంకర్షణో వర్ధతా ఓం భగవాన్ ప్రద్యుమ్నో వర్ధతా అనిరుద్ధో వర్ధతా ఓం భగవాన్ పురుషో వర్ధతా సత్యో వర్ధతా ఓం భగవాన్ అచ్యుతో వర్ధతా అనంతో వర్ధతా ఓం భగవాన్ వాసుదేవ ప్రియత సంకర్షణ ప్రియత ఓం భగవాన్ ప్రద్యుమ్న ప్రియత అనిరుద్ధ ప్రియత ఓం భగవాన్ పురుష ప్రియత సత్య ప్రియత ఓం భగవాన్ అచ్యుత ప్రియత అనంత ప్రియత ఓం భగవాన్ వాసుదేవ శాంతిరస్తు ఓం భగవాన్ జన్మశాంతిరస్తు ఓం భగవాన్ పురుష శాంతిరస్తు ఓం భగవాన్ అచ్యుత శాంతిరస్తు స్తు పరో దేవో వాసుదేవోస్తు శుద్ధయే కేశవచ్చ శ్రీమన్నారాయణస్తదా శుద్ధయే విష్ణురస్వాధ్య శుద్ధయే మధుసూదనః త్రివిక్రమో వామనస్థ శ్రీధరస్తాస్తు శుద్ధయే శుద్ధయే స్థుతివిద్మదిః దామోదర శుద్ధయేస్తు పద్మనాభోస్తు శుద్ధయే విహంగమస్తు శుద్ధయే మధుసూదనాన్ విద్యాదేవ కపిలో విశ్వరూపోస్తు శుద్ధయే విహంగమస్తు క్రోడాత్మా శుద్ధయే వడపాలనః ధర్మో ధర్మోవాగేశ్వరో దేవ ఏకార్ణవశయస్తుధా దేవ కూర్మపాదాలధారకః నారసింహోస్తు శుద్ధయే అమృతాహరణశ్చాపి శ్రీపతిష్టాస్తు శుద్ధయే కాంతాత్మారాహజిత్యాస్తు కాలనేస్తు శుద్ధయే పారిజాతేస్తు భగవాన్ నిక్రోధ క్షేణస్తదా ఏకశృంగధనుశ్చాస్తు వామనశ్చాస్తు శుద్ధయే త్రివిక్రమోదరశ్రీహరాయధరిస్తుభాగः వేదవిఖ్యాస్తు శుద్ధయే రామోధరధరస్తాస్తు కృష్ణశ్చాస్తు శుద్ధయే శుద్ధయేస్తు సదా కల్కి సర్వదోషక్షయకరः శుద్ధయేస్తు దేవ పాదాలశైలపురుః శుద్ధయే సర్వ సర్వేషాత్ శివాయ ముక్తి మృత్యుభ్యాం అవిజ్ఞాయత కర్మణాం భద్రారాధనాభి సర్వదా వేదశాస్త్రాగమాదేవ ప్రధానావిష్టసంపదాం మనోరోగ్యమేధానం ధనధాన్యాదిసంపదాం రాజ్యోజనమనస్యాభేదవానస్యమంజనాం పంచకాలవిశుద్ధానాం వైష్ణవానాం తమస్యాం సత్యమంచాస్తు పునః అవిఘ్నమనిషత్తాస్తు దీర్ఘరాజిష్ణమస్తు మే సమాహితవరస్తాస్తు సంపదశ్చోత్తరోత్తరం వైష్ణవాః భగవద్భక్త ఉత్సవాహితేజసః ఏకాచలో మహాత్మానః సర్వే భాగవతోత్తమాః ఇతి జపేయుః శ్రీమద్భగవతో దేవదేవోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండ నాయకస్య దేవదేవస్య జగత్కుటుంబినః జగద్రక్షణార్థం లీలయావతేరణస్య శ్రీజ్వాలాయోగానంద లక్ష్మీనారసింహస్వామిన్ తత్కృపయా లోకకళ్యాణార్థం సంకల్పిత రాజరాష్ట్రాభివృద్ధ్యర్థం అఖండ భారతావని పునర్వ్యవస్థీకరణ సుస్థిర సుపరిపాలన అనుగ్రహ సిద్ధ్యర్థం యాదాద్రి క్షేత్రే నవాన్నిక ఏకగుండాత్మక వార్షిక బ్రహ్మోత్సవాంగత్వేన పూర్వాంగభూతం శుద్ధి పుణ్యావాజనాకేన కర్మణ స్వస్తి భవంతో బ్రువంతు కర్మణోస్తు ఓం యత్
देवोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्ड नायकस्य देवदेवस्य जगत्कुटुम्बिनः जगद्रक्षणार्थं लीलयावतीर्णस्य व्यादाध्रिनादस्य पञ्चात्मकस्वरूपस्य यादृशुतपोबलक्षेत्रस्य भक्तजनहृदयस्य आत्रत्राणपराजनस्य यादाध्रिनादस्य नवान्निक एकगुण्डात्मक वार्षिक ब्रह्मोत्सवाङ्गत्वेन पूर्वाङ्गभूतं शुद्धिपुण्यावादनाख्येन कर्मणः स्वस्ति भवन्तो ब्रुवन्तो स्वस्ति कर्मणे स्वस्ति कर्मणे स्वस्ति इन्द्रो वृद्धश्रवा श्रीमद्भगवतो देवदेवोत्तमस्य श्रीमदखिलाण्डकोटि ब्रह्माण्ड नायकस्य देवदेवस्य जगत्कुटुम्बिनः जगद्रक्षणार्थं लीलयावतीर्णस्य श्रीमन्नारायण चतुर्धावतार कृते यादाध्रिनादस्य श्रीलक्ष्मीनारायणस्य चतुर्धावतारस्य कलौ यादाध्रिनादस्य पंचभूतात्मकस्य पंचबालजनकस्य षट्चक्रहृदय सम्पूजितस्य सप्तसागरै सप्तकुलपर्वतै सप्तद्वीपै सप्तऋषिसेव्यमानस्य सुखपराशर वेदव्यासादिभिः परिवृतस्य अष्टलोकपालकैः अष्टदिग्गजैः अष्टवसुभिः नवब्रह्मभिर्नवनाद सिद्ध्या विद्याधरै आराध्यमानस्य यादाध्रिनादस्य पञ्चात्मकस्वरूपस्य यादृशुतपोबलक्षेत्रस्य भक्तजनहृदयस्य आत्रत्राणपराजनस्य प्रह्लादकसंरक्षकस्य श्रीलक्ष्मी नृसिंहस्वामिन् तत्कृपया लोककल्याणार्थम् विश्वशान्त्यर्थम् अखण्ड भारतावनि पुनर्व्यवस्थीकरण सुस्थिर पालन सुपरिपालन अनुग्रह सिद्ध्यर्थम् यादाद्रिक्षेत्रे नवान्निक एकगुण्डात्मक वार्षिक ब्रह्मोत्सवाङ्गत्वेन पूर्वाङ्गभूतम् शुद्धिपुण्यावाचनाख्येन कर्मणः वृद्धिम् भवन्तो ब्रुवन्तु वृद्धेवरणाष्टुदयप्पावकायासु जातकस्य भोयास्विन्द्रः सागो राजावरुणो जातिमध्ये सत्यानृते अवपश्यन् जनानाम् देवादिविगृह्णन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति चक्षुषा पश्यदा पश्यवया तनवपस्पृशतत्वचम् मे पवमानस्सु वर्जनः पवित्रवत् शुक्रेण देवदेव्यते पवित्रमर्चिषे पवित्रेण सवेन च वैश्वदेवी पुनदे देव्यागात् वैश्वानरो रश्मिभिर्मा पुनादु
संभृतगोरसास्मै सरस्वती संभृतोरसः ब्राह्मणेष्वमृतलोहितावमानेर्दुसल्दुनः समर्थयन्तुनः समाहृतमाने स्वस्यनेः घृतश्चनः ब्राह्मणेष्वमृतलोहिता येन देवाः पवित्रेण आत्मानं भुवते सदा सहस्रधारेण पुनन्दुना राजापत्यौ पवित्रौ निरन्वयौ येन ब्रह्मविदो वयौ पूर्णं ब्रह्ममुने महेन्द्रसुनीते सह वामुनादौ स्वस्य वर्णसमीच्य यमो राजा प्रभराभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु शुचेवो हव्यापरदश्रुते नागोधयो यद्भरगोसुरेभ्यः सत्यमृतदापायन्धुजन्मानश्रुतयः पावकाः निःश्रुतिव्रतरवश्रुतिर्विद्मश्रुतिः कवेः रोददाहुदा विलग्धे श्रुतयस्तव शुक्राभ्यानन्दयेरते ज्योतिगोष्यर्चयः ॐ भद्रार्णेभ्यं देवार्यमाशनयेन्द्रो बृहस्पतिः विष्णुरुक्रमः ब्रह्मणे प्रत्यक्षं ब्रह्मादेव प्रत्यक्षं ब्रह्म वदिष्यामि सत्यं वदिष्यामि भक्तारमवतु अवतु भक्तारो शान्ति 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 भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्तुष्टुवागोसस्तनोभिः देवहितय्यदायुः इन्द्रो वृद्धश्रवाः पूषा विश्ववेदाक्षारिष्टनेमिः बृहस्पतिर्दधातु शान्ति शान्ति शान्तिः नमो ब्रह्मणे नमो स्पग्नये नमः पृथिव्ये नमो ओषधेभ्यः वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि शान्ति शान्ति शान्तिः नमो वाचे याचोदितायाचानदितादस्ये वाचे नमो नमो वाचे नमो वाचस्पतये नमर्षिभ्यो मन्त्रवदेभ्यो मावामृधयो मन्त्रगतो मन्त्रवदयः पराधर्वाहमृधे मन्त्रगतो मन्त्रवतीन् पराधाम् वैश्वदेवे बालवत्यासगोस्तां जुष्टाम् देवेभ्यः शर्म विश्वमिदं जगतु भूनं वदिष्ये भुवनं वदिष्ये वेदो वदिष्ये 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 तस्माहमिदमुपस्तरणं मे तरणं मे प्रजायै पशूनां भूजादुपस्तरणमहं प्रजायै पशूनां भूजासम् पादौ मामा आशिष्टम् मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुवदेन् देवेभ्यो वाचमुध्यासकम् मनुष्येभ्यस्तवा देवा वन्दु शोभायै पितरो न वदन्तु शान्ति शान्ति शान्तिः रात्रः परिधीगदा अन्तमा भवसमृडेकादरस्वती देव्यमसन्दृशे प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्मम प्रतिष्ठायाश्च स्मह्य प्रतिष्ठस्व तगुम्भ अन्य आवात परान्यो वाद यत्र वहाय ततो वात ते गृहे मृतस्य निधर
इन्द्रस्य गृहासिदं वा प्रपद्ये सगस्साश्व ओ प्रपद्ये देवहितं वरसात् शुक्रवच्चरद सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावदेतमस्तु मा विद्विषावहै सहना भवतु सहनौ भुनक्तु वीर्यं करवावहै तेजस्विनावदेतमस्तु मा विद्विषावहै शांति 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 ओम दीप
प्रज्वलनं कुर्यात् उत्तीप्यस्वजातवेदो भग्नं भजनममा भजो सर्वक्रमावः जीवनं च दिशो दिशो ज्योतिष्पतिं त्वा साधयामि ज्योतिर्विदं त्वा साधयामि ज्योतिष्मतीं त्वा साधयामि ज्योतिष्कृतं त्वा साधयामि ज्योतिर्विदं त्वा साधयामि भास्वतीं त्वा साधयामि ज्वलन्तीं त्वा साधयामि मल्मलाभवन्तीं त्वा साधयामि दीप्यमानां त्वा साधयामि रोचमानां त्वा साधयामि निदस्रां त्वा साधयामि बृहद्योतिरं त्वा साधयामि बोधयन्तीं त्वा साधयामि जाग्रतीं त्वा साधयामि उद्वेप्यस्वजातवेदो भग्नं निरनिं मम पशोगुष्ठवह्यमावः जीवनं च दिशो दिशा दीपराजाय नमः एते गन्धाक्षरपुष्पधूपदे पूत्तरयाभरणाद्यलङ्कारा सर्वोपचाराः सेपटो दीपान् ओम रं तेजसे पटु दीपान् प्रज्वाल्य उद्दीप्तवेदो मरुदे मम पशोगुष्यमावः जीवः जीवनं च ओतिषा शुभो मुहूर्तो अस्तु दीपान् प्रज्वाल्य ओम उद्दीप्यस्वजातवेदो भग्नं निरनिं मम पशोगुष्ठवह्यमावः जीवनं च दिशो दिशा दीपान् प्रज्वालयामि दीपान् प्रज्वालयामि पृष्ठो विश्वाहोषधीराविवेश वैश्वानरः सहसा पृष्ठो अग्निस्सना दिवासरिषः पातु नक्तो ॐ दीपराजाय विद्महे स्वप्रकाशाय धीमहि तन्नो प्रचोदयात् साधकस्थान् दर्भान् गृहीत्वा अर्घोपिण्डस्य साक्षितमर्घ्यपात्रम् अतः कर्गजलम् अर्घजले सिञ्चन् कुम्भमुत्थाय प्रणवेन कुम्भमुत्थाय पुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु धनधान्य समृद्धिरस्तु वेद समृद्धिरस्तु आग्नेयामि पापं तत्प्रतिहतमस्तु सर्वसम्पदमस्तु सर्वशोभनमस्तु यादा वृक्षेत्राभिवृद्धिरस्तु भक्ताभीष्टफलसिद्धिरस्तु ओम शतभारको सहस्रधारम् अपरिमितभारमच्छिद्रमन्तरक्षय्य परमं पवित्रम् भगवान् वासुदेव पुनातु स्थानानिदेशानि सहस्रबाहो वैद्यनाभिमानं परिरक्षयन्तु ओम राक्ष्यां श्रीवासुदेवो मार्चयेतात् ओम दक्षिणायां सङ्कर्षणामार्चयेतात् ओम प्रतीक्षां प्रत्युम्नामार्चयेतात् ओम दीक्षां मार्चयेतात् ओम ऊर्ध्वायां शिखराधर महापुरुष मार्चयेतात् श्रीवैष्णवेभ्यः नानागोत्रेभ्यः नानानामेभ्यः वासुदेवमन्त्रयजमानस्य मनसोत्साह परिमितहिरण्यं तुभ्यमहं सम्प्रदये पुण्याः वासनजलेन सर्वसंभारादीन् च सम्प्रोक्ष्य ॐ येन देवाः पवित्रेण आत्मानं वरदे सदा तेन सहस्रधारेण
सदाद्यामगो हिरण्मयो तेन ब्रह्मविदो भयो भूतं ब्रह्म पुनेमहे इन्द्रस्य नेते सह मा पुनातु सोमस्वस्या वर्णः समेक्षा यमो राजा मूर्धयन्त्या पुनातु प्राणायाम्या पश्यपुत्र प्रजया योजेन एवं वेद श्रेष्ठानि श्रेष्ठानि द्रव्याणि द्रव्याणि देहि चित्तिं दक्षस्य सुभगत्तमस्मि सुभगत्तमिति सुभगात्तम् अस्मेत्यस्मे हव्यं समया समयाति अति जाति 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 ओम स्वस्ति ओम अनाधृष्टावरस्तादग्नेराधे बच्च आयुर्मेदाः पुत्रवादे दक्षिणदगिन्द्रस्याधे पत्ये प्रजामेदाः सुषदापश्चाद्देवस्यास विदुराधे पत्ये चक्षुरमेधा आश्रोतिरुत्तरतो धातुराधे पत्ये रागस्पोषम् मेदाः विधृतिरुपरिष्टाद्रहस्पतेराधे पत्योजो मेधा विश्वाभ्योमानाष्ट्राभ्यस्पाहि मनोरश्वासे कश्यपस्य त्रिगायुषम् जपदग्ने स्त्रिगायुषम् यद्देवानान्त्रिगायुषम् तन्मे अस्तु त्रिगायुषम् येन धाता बृहस्पतिरिन्द्रस्य जायुषे पावतु तेन देववामि ब्रह्माणा जीवाता वे जीवानाय दीर्घायुत्वाय बलाय वर्चासे सुप्रजास्त्वाय जासा अथो जीव शरदः शतम् ओम भवजत भानाद संजोः अग्निस्त्रेणुत्रिधातोऽन्याक्षेदविदथा कपिः सत्रे घोरे गादशागो जिहाम् यक्षच्च विप्रजच्छदा विप्रोधोतः परिष्कृतः न बन्धा बन्धके सभे इन्द्राविष्टो दृगम्भताश्चम्बरस्तनवपुरो नवदिन्दष्टधिष्टल् शतम् वर्चदः सहस्रम् ददाकतो अथो प्रत्युदरश्च वेदान् उत भाताभिः च मन्नभेन दभेत्वा जहति पुत्रदेवाः अथा प्रवेद्रुद्रमिन्द्रो हरिश्चल् सखे विष्णो वितरम् विक्रमस्व रोचनो रोचभानः शोभनः शोभमानः कल्याणः प्रतिभागनादे दिमः प्राते भागान्नादा धीमाः ओ आयुर्विश्वम् विश्वमायुरसे महि प्राजान्दाशाराधीनिधे यस्मै शातञ्जीवे मदातो वयन्ते चिक्रदत्स्वपाह्य भूवदग्ने व्याजस्वरो दासे पुरुचे युञ्जन्तु त्वा भरत विश्ववेदसामन्नाय रवासारातहौयम् दूरे चित्सन्तापरशास इन्द्रवाच्या वयन्तु सख्याय विप्रम् युद्धा
क्षत्रीं बृहते मर्कमस्मै सौत्रामन्यादधूषन्त देवाः अभ्यर्था राजा वरुणाह्वयत सोमस्त्वाह्वयत पर्वारेभ्यः इन्द्रस्त्वाह्वयत विद्याभ्यश्येन भूत्वा विशापातेमाः शेन हव्यन्नायत्वा परस्मादन्यक्षेत्रे अपारब्धम् चरन्तम् अश्विना पन्था गृणताम् सुगन्धा इमम् सा जाताभिसंवेशध्वम् ह्वयन् दत्त्वा प्रतिजनाः प्रतिमित्रा वृषता इन्द्राग्ने विश्वे देवास्ते विषक्षेमामधिधरन् यस्ते हवम् विवदत्स जातो यश्च निष्ट्याः अपाञ्चमिन्द्रतम् कृत्वा क्षेममिह वागमया ஆனுடையான் அகதே கொண்டு வந்து தானே இன்னருள் செய்து என்னை முத்தவம் தானானான் மீனாய் ஆமையுமாய் நரசிங்கமாய் குரலாய் தானார் ஏனமுமாய் கற்கியாம் இன்னும் கார்வண்ணனே पुरुषशतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते आवहं देवि तन्वाना वासागं शिवभगवश्च अन्नपाने च सर्वदा ततो मे श्रियावः लोमसां बलभिः सह स्वाहा शतमानं भवति शताय पुरुषशतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते तथास्तु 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 शीघ्रमेव पुनर्दर्शन सुमंगली सिद्धिरस्तु शुभम आशिषस्तु यजमानस्य माः रोचमान शोभन शोभमान कल्याणः इदन्ते दक्षिणवृषभैः द्रव्यः इन्द्रोदयपराजयादि राजो राज सुराजयाति यादादि लक्ष्मीनाथमस्तं सम्पूर्ण अनुग्रह सिद्धिरस्तु నాకు రెండు ఇచ్చారు ఇదంతే దక్షిణవృషభైः ద్రవ్యः ఇంద్రోదయాతి నపరాజయాతి రాజో రాజ సురాజయాతి వేదమే అర్చకులది వేరే మాది వేద పండితులది వేరే అంటే ఒక్కొక్క
హలో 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 చెయ్యి. హలో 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 పర్యంకాయ గరుడవాహనాయ వాసుదేవాయ నమః పీతవాససే సంకర్షణ ప్రత్యుమ్నానిరుద్ధయ శ్రీశవరాహ నృసింహ వామన త్రివిక్రమ రామ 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 నమోస్తుతే అసుర దైత్య యక్ష రాక్షస భూత పిశాచ సిద్ధ యోగిని భాగిని బ్రహ్మ రాక్షస వినాయక పూతనా రేవతి స్కంద భోగమ అన్యాశ్చ మహాగ్రహాన్ హర హర దహర పద పద భగవద శవ శవ పాదయ పాదయ ఆర్యారాఖ్యాత గృహాణ గృహాణ ఆవిరావిర ధ్వంసయ ధ్వంసయ త్రాసయ త్రాసయ దుర్గ్య దుర్గ్య చక్రే నగరయ వజ్రే వజ్రేయు సహస్రారాయ జయ జయ విజయ విజయ ఆనందాభాయ అప్రతిహ సహస్రవేద ప్రజ్వల ప్రజ్వల జ్వల జ్వల విశ్వరూప మహాపురుష పద్మనాభవశీకరణ సర్వభూతవశీకరణ శంకర జగదాధర సర్వరాగ ప్రవర్తన సర్వలోకసారణ సర్వదేవ మహేశ్వర సర్వగ్రహ నివారణ సర్వయంత్ర ప్రభంజన సర్వదుఃఖ ప్రశమన సర్వద్వయ వినాశన సర్వబంధ విమోక్షణ సర్వదుస్వప్ననాశన సర్వభూతనమస్సుర సర్వభూతామర్ధన జనార్దన నమోస్తుతే. రక్షాసూత్రాధిదేవతా హేదే గంధాక్షర పుష్పధూపదీపత్రయాభరణాద్యలంకారాः సర్వోపచారాः. అనుహవం పరివాదం పరిక్షపౌ దుస్వప్నం దురితం తద్విషజ్యోతిషామ్యహం అనుహోతం పరిహోతగం జగనేర్యయసాకునౌ మృగస్య సురలక్ష్మ్యా తద్విషజ్యోతిషామ్యహం ఆరాతే అగ్నిరస్త్వారాత్మరసురస్తుతే నివాతే త్వాభివర్షద స్వస్తిరే వనస్పతే స్వస్తి మే సువనస్పతే నమస్య కృత్సదే రుద్రాయ నమో రుద్రాయ చ కృత్సదే గోష్ఠమసి నమస్తే అస్తు మామాహింసి శివసి నమస్తే అస్తు మామాహింసి రుద్రాదేవ శకునే సామగాయ జ బ్రహ్మపుత్ర ఇవ సవనమేషసి స్వస్తి శకునే అస్తు ప్రతినస్తు మనా భవ మమాగ్నే వర్చో విహవే స్వస్తు వయం త్వేందా ప్రతిష్టస్త్రస్తయాధ్యక్షేణ పృతనాజయేమ మమ దేవా విహవే సందు సర్వ ఇంద్రావందో మరుదో విష్ణురగ్నిః మమ అంతరిక్షమరుగోపవస్తు ప్రాతః పవనాత్ పామే అస్మిల్ మయి దేవాద్రవిధమాయ జల్ధాత్ మయ్యాశీరస్తు మయి దేవహూతిః దేవ్యాహోతారాబలిహల్నపూర్వ ఇష్టాస్య అయ్యయ్యజంతు మమయాని హవ్యాకోదిః సత్యా మనసో మే అస్తు. దేవీ షడుర్వీరురుణః కృణోత స్వే దేవాస ఇహ వీరయధ్వం.
अग्निर्मन्युम् प्रति नुदन् पुरस्तादब्धो गोपाः परिपाहिनस्त्वम् प्रत्यञ्चोयन्तु निगुतः पुनस्ते चित्तम् प्रबुधारिणी ततो धाता धातॄणाम् भुवनस्य यस्पदर्देव गोंसवितारमभिमातिशाहम् नो भा बृहस्पतिर्देवाः पान्तु यजमानन्यर्थात् पुरव्यचा नो महिषः शर्म यगोषधस्मिन् हवे पुरुहूतः पुरुक्षे हर्यश्वमृणयोन् रपानारेरिसोमापरादाः येन स्वपत्नापदो भवन्निभ्रामवबाधामहेतान् वसवो रुद्रादित्या उपरिस्पृश गोत्रम् वेत्तारमधिराजमक्रल्ल अर्वाञ्चमिन्द्रमुदो हवामहे योगोजित्थनविदस्वजित्यः इमन्नो यज्ञम् विहवेरिरस्वास्य गुरुम् हरिवो मेदिलम् त्वा विश्वरूपाः पशवो वदन्ति धेनुर्वाघस्मानुपसुष्ठुवैते प्रजासृजेयेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणात् रुद्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात् द्वादशादित्या रुद्रा वसवः सर्वाणि च छन्दागुंसे देवसमुत्पद्यन्ते नारायणात् प्रवर्तन्ते नारायणे प्रलीयन्ते एतद्ऋग्वेदशिरो योधीते ॐ अधनित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विदिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदगो सर्वम् यद्भूतौ यच्च भव्यौ निष्कलङ्को निरञ्जनो निर्विकल्पो निराख्यातशुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति एतद्यजुर्वेदशिरो यो भूते ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्यपरिष्टात् ओमित्येकाक्षरम् लम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरम् पदम् यो ह वै नारायणस्य स्याष्टाक्षरम् पदमध्येति अनपब्रुवः सर्वमायुहेति इन्दते प्राजापत्यम् राजस्पोषज्ञोपत्यम् ततो मृतत्वमश्नुते ततो मृतत्वमश्नुत इति य एवं वेद प्रत्यगानन्दम् ब्रह्मपुरुषम् प्रणवस्वरूपम् अकार उकारमकार इति काले कथा समहरत्तदेततोऽपिति मुक्त्वा मुच्यते योगी जन्मसंसारबन्धनात् ॐ नमो नारायणायेति मङ्गलभासकः वैकुण्ठभुवनलोकं गमिष्यति पुण्डरीकम् विज्ञानधनम् अस्मात्तडिदाभन्मात्रम् ब्रह्मण्यादेवके पुत्रो ब्रह्मण्यो मधुसूदनम् सर्वभुक्तस्थमेकम् नारायणम् कारणरूपमकारपरब्रह्म
प्रातरथर्वशिरो योधीते प्रातरधीयान रात्रिकृतन्तापल्लासयते सायमधेयानो दिवसकृत पापल्लासयते माध्यन्दिनमादित्याभिमुखो धियानः सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति एवं वेद इत्युपनिषत् सह नो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः जातवेदो कामश्वं पुरुषं जगत् अभिभ्रदज्ञागैः श्रिया मा परिपातया गोविन्दा गोविन्दा प्रवाच्याय परार्थमघवन्निन्द्रसुम्पदे राजसुराजयाति यत्पुरसम्भृतं ॐ विश्वेत्ताते सवनेषु प्रवाच्या राजगर्भमघवन्निन्द्रसुम्पदे परावतं यत्पुरसम्भृतं तस्य वावृणाश्वरभाय ऋषिबन्धवे ॐ बृहत्सा नक्षत्रवृद्धवृष्णियं कृष्णभोजस्वभिदमुग्रवीरौ इन्द्रस्तोमेन पञ्चदशेन मध्वभितौ वातेन सगरेण रक्षा वातेन सगरेण रक्षा अस्तु कृष्णाय धीमहि तन्नो नारसिंह प्रचोदयात् देव्यै च विद्महे विष्णुभक्त्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् विष्णुभ्यानन्दाय सर्वस्तोमोति रात्रवुत्तमहर्भवति सर्वस्याप्यै सर्वस्य दिक्ये सर्वमेव तेनाप्नोति सर्वं जयति